येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उन् ऋलृक् ए ओं ऐ औ छायवरट् लन् यमगणनं जभै घडदश् जबगडदश् ख फ च ट त चटत कपै शस्सर् हल् इति माहेश्वराणि सूत्राणि। अथाष्टाध्यायी सूत्रपाठः। चतुर्थोऽध्यायः। द्वितीयः पादः। ठञ् कवचिनश्च ब्राह्मणमाणववाडवाद्यन् ग्रामजनबन्धुसहायेभ्यस्तल् अनुदात्तादेरै खण्डिकादिभ्यश्च चरणेभ्यो धर्मवत् अचित्तहस्तिधेनोष्ठक् केशाश्वाभ्यां यैच्छावन्यतरस्यां पाशादिभ्यो यः खलगोरथात् इनित्रकट्यचश्च विषयो देशे राजन्यादिभ्यो वै भौरिक्यादि ऐषुकार्यादिभ्यो विधल्भक्तलौ सोऽस्यादिरिति छन्दसः प्रघातेषु संग्रामे प्रयोजनयोद्धृभ्यः तदस्यां प्रहरणमिति क्रीडायाम्नः घयसास्यां क्रियेतिन्यः तदधीते तद्वेद क्रतूक्तादिसूत्रान्ताठक् क्रमादिभ्यो वुन् अनुब्राह्मणादिनिः वसन्तादिभ्यष्ठक् प्रोक्ताल्लुक् सूत्राच्चकोपधात्
छन्दो ब्राह्मणानि च तद्विषयाणि छन्दो ब्राह्मणानि च तद्विषयाणि छन्दो ब्राह्मणानि च तद्विषयाणि तदस्मिन्निति देशे तन्नाम्नि तदस्मिन्निति देशे तन्नाम्नि तदस्मिन्निति देशे तदस्मिन्निति तदस्मिन्नस्तीति देशे तन्नाम्नि क्षम्यतां तेन निर्वृत्तं तेन निर्वृत्तं तस्य निवासः तस्य निवासः अदूरभवश्च अदूरभवश्च ओरै ओरै मतोश्च जङ्गात् मतोश्च बह्वजङ्गात् बह्वचः कूपेषु बह्वचः कूपेषु उदक्च विपाशः उदक्च विपाशः संकलादिभ्यश्च स्त्रीषु सौवीरसाल्वप्राक्षु सुवास्त्वादिभ्योऽण् रोणी कोपधाच्च ऊञ्छन् कटजिलशे निरढन्यै उञ्छन्कठजिलशेनिरढञ्य न्यकट्ठकः ण्ययफक्फीण्यकट्ठकः ण्ययफक्फीण्यकट्ठकः अरीहणकृशाश्वरिष्यकुमुदकाशतृणप्रेक्षाश्म अरीहणकृशाश्वर्ष्य कुमुदकाशतृणप्रेक्षाश्म अरीहणकृशाश्वर्ष्य कुमुदकाशतृणप्रेक्षाश्म सखिसङ्काशबलपक्षकर्णसुतङ्गम सखिसङ्काशबलपक्षकर्णसुतङ्गम प्रगतिन्वराह कुमुदादिभ्यः जनपदे लुप् धन्यवादाः। इदानीम् ये केऽपि वक्तुमिच्छन्ति कृपया हस्तं प्रसारयन्तु। रामकृष्णन् श्रीनिवासन्। नमस्ते महोदय, श्रूयते वा? श्रूयते। तृतीयोऽध्यायः द्वितीयपादः 41 तः भू सर्वयोर्धारिसहोः सर्वकूलाभ्यकरीशेषु कषहां मेगत्ति भयेषु प्रियहां क्षेमप्रिय मर्देञ्च आशिते भुवकर्णभावयोः संज्ञायां वृद्धि धारि सहिता सपि दमहां गमश्च अन्तात्यन्ताद्दूरपार सर्वानन्तेषु दहाम् आशिषि हनहाम् उपे क्लेश तमसोः
कुमारशीर्षयोर्निनिः लक्षणे ध्याया पत्योष्टक अमतुष्य कर्तृके च शक्तौ हस्ति कपाटयोः पाणिघ ताडघौ शिल्पिनी आड्ड सुभग स्थूलफलित नग्नान्त प्रियेषु व्यर्थेष्वच्वौ कर्णे क्विन् कर्तरि भुव कृष्ण कुकङौ स्पृशोनुदके क्विन् ऋद्विक् तद्रक् स्रग् दिगुष्णिकञ्चु युजि कुञ्चाञ्च चदादिषु वृषो नालोचने कच्च सत्सु द्विष द्रुह दुह युज विद भिरच्छिरतीनि राजा अनुपसर्गे विक्विप भजोन्विः छन्दसि सहहां वहश्च कव्य पुरीशेषु न्युट् हव्येनन्तपादं जनसन कनक क्रम नमोवित् अदोनन्ने कव्ये च दुदकब्दश्च मन्त्रे स्वेदवहोक्तां सस्फुरोडासोऽस्मिन् अवेयजहां विजुपे छन्दसि अदो वनिपश्च अन्येभ्योऽपि दृश्यन्ते क्विप्च रथक्क च क्षिप्यजातौ निनिस्थाच्छील्ये कर्तर इपमाने व्रथे बहुलमाभीक्ष्ण्ये मनः आत्ममाने कश्चन भूते करणे जहां। धन्यवादः महोदय। इशु राम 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 महोदय। तृतीयाध्यायस्य द्वितीयः पादः 1 to 21। कर्मण्यन ह्वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिख्यः गापोष्टक हरेतेरनुद्यमने च वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोः रमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृञो हेतुताच्छील्यानुलोम्येषु दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपि लिपि बलिभक्ति कर्तृचित्र क्षेत्र संख्या जंघा बाह्वहर्यत्तद्धनररुषु। धन्यवादाः महोदय। राम राम राम। धन्यवादाः। श्याम सुब्रमण्यन। राम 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 महोदय। तृतीयाध्यायस्य प्रथमः पादः प्रत्ययः परश्च आदिदातश्च अनुदातौ सुप्रीतौ गुब्दिच्कित् हसन् मान् भददान् शान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मण समान कर्तृकादिच्छायां वा सुप आत्मनः क्यच् काम्यच्च उपमानादाचारे कर्तृख्यं सलोपश्च वृषादिभ्यो भुव्यच्वे लोपश्च हलः लोहितादि दाज्भ्यः सुप आत्मनः क्यच् इति भवती उक्तवती। सुप आत्मनः तत्र विसर्गस्य अर्धविसर्गं
उच्चारणं कर्तुं शक्यते वा? सुप आत्मनः क्यच सुप आत्मनः क्यच समीचीनं वा? एवं काम्य समीचीनम्। उपमानादाचारे कर्तृः क्यङ् सलोप्यश्च वृषादिभ्यो एकनिमिषं यत्र विसर्गः आगच्छति तदनन्तरं यदि क अस्ति कवर्गस्य ककारः अस्ति चेत् तर्हि अर्धविसर्गम् अर्धविसर्गस्य उच्चारणं कर्तव्यं। कर्तुः क्यङ् सलोपश्च कर्तुः क्यङ् सलोपश्च कर्तुः इति पूर्ण उच्चारणं नावश्यकं। कर्तुः क्यङ् सलोपश्च कर्तुः क्यङ् सलोपश्च सलोपश्च तत्र सकारस्य श्रवणं मास्तु। सलोपश्च कर्तुः क्यङ् सलोपश्च पश्च इति वदति चेत् सकारस्य श्रवणं भवति। वस्तुतः तत्र शकारः अस्ति, शिवशकारः, तालव्यशकारः। सलोपश्च सलोपश्च एवम् आगन्तव्यम्। वृषादिभ्यो भुव्यच्वे लोपश्च हलः लोहितातिदाज्भ्यश् कष्टाय क्रमणे कर्मणो रोमन्थ तपोभ्यां वर्तिचरोः भाष्मोष्मभ्यामुद्भवने उद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां महाप्राणः कुत्र गतः? सुखादिभ्यः कर्तृवेदनायां सुखादिभ्यः कर्तृवेदनायां नमो वरिवच्चित्रं गक्यच् पुच्छभाण्डचीवराणिं मुण्डमिश्रश्लक्षलवण व्रतवस्त्रहलकलकृत तुस्तेभ्यो निच्। धन्यवादः महोदय। धन्यवादाः। इतोपि अभ्यासं करोतु भगिनी। धन्यवादाः। ओके महोदय। तर्जनी मक्वाना। आं महोदय, अहं तृतीयाध्यायस्य द्वितीयः पादे 41 सूत्र 261 वदतु शीघ्रं वदतु। सर्वयोर्दारिसहोः सर्वकुलाभ्रकरीशेषु कषः मेघर्तिभयेषु क्रियः क्षेमप्रियमद्रे च आशिते भुवः करणभावयोः संज्ञायां भृतृवृजिधारि सहितपि दमः गमश्च अन्ताद्यन्ताध्वदूरपार सर्वानन्तेषुडः व्यक्तवाचां समुच्चारणे अनोरकर्मकात् आशिषिहनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टक अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघटाढघौशिल्पिनि आज्यसुभगस्थूलपलितनघ्नान्धप्रियेषु व्यर्थेष्वक्रियः करणेख्युन् कर्तरि भुवः खिष्णुच्छुकयों स्पृशोनुदके क्विन् ऋत्विग्ददृक्स्रग्दिगुष्ण्युजिकृञ्चाञ्च यदादृशु दृशो नालोचने कैच सत्सुद्विषद्रुहदुहयुज विदभितच्छिदजिनीराज मुपसर्गेऽपि क्विप। धन्यवादः महोदय। धन्यवादाः। वेंकटेश्वरन गोपाल 20 सूत्रस्। नमस्कारं सर। चतुर्थ अध्याय द्वितीय पाद 21 तेन
तेन रक्तं रागात् लाक्षारोचना शकलकर्दमाट्टक् नक्षत्रेण युक्तः कालः लुभविशेषे संज्ञायां श्रवणाश्वत्थाभ्यां द्वन्द्वाच्च दृष्टं साम द्वन्द्व एकनिमिषं द्वन्द्वाच्छः द्वन्द्वाच्छः दृष्टं साम कलेर्भक् कामदेवाढ्यौ परिवृतो रथः पाण्डुकम्बलादिनिः द्वैप वैयाग्रादङ् कौमारपूर्ववचने तत्रोद्धृत ममत्रेभ्यः कण्डिलाच्चैतरिवृते संस्कृतं भक्षाः शूलोख्याद्यत् दद्नष्टक् उदश्वितोऽन्यतरस्यां क्षीराड्नै सास्मिन् पौर्णमासीति संज्ञायाम् आग्रहायण्यश्वात्थाटके विभाषा आग्रहायण्यश्वत्थाटक विभाषा फाल्गुनी श्रवण कार्तिकी चैत्रीभ्यः सास्य देव श्रवणा कार्तिकी चैत्रीभ्यः विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः सास्य देवता तस्येत् शुक्राधन अपोनप्त्र पानप्तृभ्यां गः छ महेन्द्राधानौ च सोमाश्चन् वायुमृतु। ओके सर, धन्यवादः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृतं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। सर्वेभ्यः राम राम राम। श्वः मिलामः।